भारत फ्रांस देशाभ्यां वैश्विकातङ्कवादं विरुध्य कार्याचरणाय पुनरपि सङ्कल्पितम्। इज्रायेल देशे आतङ्क्याक्रमणस्य निन्दापुरस्सरं गाजा क्षेत्राय मानवीयसहायतायै संघर्षविरामाय बन्धकानां तत्क्षणं विमुक्तये कृतमस्ति आह्वानम्। बिहार राज्ये लालू यादवः अद्य आकारितवान् विधायकदलीयम् एकम् उपवेशनम्। नीतीशकुमारस्य प्रतिपदं कुरुते निरीक्षणं। राजनीतिके प्लवंगमे प्रशासनिक पुलिस सेवाधिकारिणाम् अपि स्थानान्तरणम्। कलकत्ता उच्च न्यायालयस्य द्वयोः न्यायाधीशयोः परस्परं विवादम् आलक्ष्य उच्चतम न्यायालयेन कृतं संज्ञानम्। 5 न्यायाधीशानां न्यायिकगणः अद्य कुर्यात् विशेषवादश्रवणम्। परस्परं राजनीतिकदलसम्बद्धं कार्यं कर्तुं सन्त्यारोपाः। प्रधानमन्त्री नरेन्द्र मोदी अद्य देहल्यां NCC-PM रैली इत्येतत् सम्बोधयेत्। श्रेष्ठ सैन्य छात्रेभ्यः प्रदास्यति पुरस्कारान्। ग्रामेभ्यः सरपंच पदभाजाः स्वयं सहायता समूहानां महिलाः अपि कार्यक्रमे भवेयुः सम्मिलिताः। उत्तराखण्ड प्रशासनेन संवृद्धः समान नागरिक संहिता समितेः कार्यकालः। मुख्यमंत्री धामी उक्तवान् प्रारूपे प्राप्ते सति संहिता प्रवर्तन दिशि भविष्यति कार्यम्। फरवरी मासे 5 दिनाङ्कतः 8 दिनाङ्कं यावत् विधानसभायाः विशेषसत्रम्। इंग्लैण्डं दलं विरुध्य हैदराबाद निकषस्पर्धायाः अद्य तृतीयं दिनम्। द्वितीये दिने 7 स्तोभानां हानौ एकविंशत्यधिकचतुश्शत धावनाङ्कान् समर्ज्य भारतदलं पादोनद्विशतं धावनाङ्कैः अग्रत्वं भजमानम्। अभिवादये, अयमहमस्मि तेजस्। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथेदानीं वार्ताः विशदय्य। भारत फ्रांस देशाभ्यां स्वसंयुक्तवक्तव्ये अक्टोबर मासस्य 7 दिनाङ्के इज्रायेल देशे सञ्जातस्य आतङ्कवादपरस्य आक्रमणस्य निन्दा कृता। सहैव इज्रायेलस्य जनैः सार्धम् ऐक्यमपि अव्यक्तीकृतम्। उभाभ्याम् एतस्मिन् सङ्घर्षे सामान्य नागरिकाणां जीवनस्य महत् क्षतेः निन्दा कृता। एताभ्याम् अन्ताराष्ट्रीय मानवीय नियमानां सम्मानने गाजा क्षेत्रे च प्रभावित जनसंख्यां यावत् सहायतां प्रापणाय युद्धविरामस्य आवश्यकता दृढतया उक्ता। उभाभ्यां नेत्राभ्यां समस्त बन्धकानां तत्कालमेव मुक्तिः अपणं मुक्तिरपि निर्दिष्टा। ताभ्याम् एतस्य पुष्टिः कृता यत् क्षेत्रे स्थायी शान्तये स्थिरतायै च इज्रायेल फिलिस्तीन देशयोः जनेभ्यः राज्यद्वयस्य समाधानाय राजनीतिक प्रक्रिया आवश्यकी अस्ति इति। अनुमीयते यद् एकदा पुनः नीतीशकुमारः NDA दले गन्तुं शक्नोति। वस्तुतः कांग्रेस दलस्य नेतुः राहुल गान्धिनः भारत जोड़ो न्याययात्रा काले बिहारे नीतीशकुमारस्य मिलनस्य चर्चा आसीत्, किन्तु जदयू दलेन अधुना एतस्य स्पष्टीकरणं कृतं यत् तेन निषिद्धम्। सुशील मोदी वक्तव्ये उक्तवान् यद् राजनीतौ द्वारपिधानम् अनित्यमस्ति, तस्मात् कदापि कस्यापि अनावरणं सम्भवति। लोकसभा चुनाव की रणनीति पर विचार और जहाँ तक देखिए नीतीश कुमार या जदयू का सवाल है, राजनीति में हमेशा दरवाजा बंद नहीं रहता जी। तो दरवाजा बंद रहता, आवश्यकता पड़ने पर खुल भी सकता है जी। अब खुलेगा कि नहीं खुलेगा जी, क्या होगा ये मैं नहीं कह सकता हूँ। एतन्मध्ये बिहारस्य भूतपूर्वः मुख्यमंत्री जीतन राम मांझी कथयति यत् अधुना बहुदिनानि यावत् नीतीशस्य RJD इत्येतेन सार्धं संघटनं न चलिष्यति, यतः सः विगतदिवसेभ्यः एतद् विरुद्ध्य बहुभाषते। इसके बारे में बहुत दिन पहले तो नहीं, हाल ही में हमने ऐसा कहा था कि 20 जनवरी के बाद 30, 31 तक, 25 तक कुछ न कुछ बिहार में परिवर्तन होगा। गत दिनों में नीतीश कुमार राजद के खिलाफ बहुत सारी बातों को कहने का उन्होंने काम किया है।
चाहे लॉ एंड ऑर्डर की बात हो, विकास की बात हो या फिर परिवारवाद की बात हो, तो ये सारी बातों से हम कयास लगा रहे थे कि अब इन लोगों का साथ चलने वाला नहीं है। बिहार विधानसभायां विपक्षस्य नेता विजयकुमार सिन्हा कथितवान् यत् राजनीतिकघटनाचक्रम् अस्माकं केन्द्रीय नेतृत्वपरा दृष्टिः अस्ति। राजनीतिक घटना चक्र पर हमारा केंद्रीय नेतृत्व का नज़र है और केंद्रीय नेतृत्व मेरा सक्षम है। सामूहिक नेतृत्व है और सामूहिक नेतृत्व बहुत गंभीरता से विचार करके ही कोई निर्णय लेंगे। पश्चिम बंगाल राज्यस्य अवैध जाति प्रमाणपत्र प्रवंचना प्रकरणम् आलक्ष्य कलकत्ता स्थितस्य उच्च न्यायालयस्य न्यायाधीशयोः अभिजीत गंगोपाध्याय सौमेन सेन इत्यनयोः परस्परं विवादम् आलक्ष्य भारतस्य मुख्य न्यायाधीशस्य डी.वाई. चन्द्रचूड वर्यस्य अध्यक्षतायां पञ्च न्यायाधीशानां गणः अद्य विशिष्टं वादश्रवणं कुर्यात्। प्रकरणस्य एतस्य केन्द्रीयान्वेषणाभिकरणद्वारा निरीक्षणार्थम् आदेशकर्त्रा न्यायाधीशेन अभिजीत गंगोपाध्यायेन न्यायमूर्तिः सेनः राजनीतिकदलविशेषाय कार्यं कर्तुम् आक्षिप्तः अस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य देहल्यां करियप्पा परेड ग्राउंड प्रांगणे इत्यत्र वार्षिकीं एनसीसी प्रधानमंत्री पथसञ्चलनं सम्बोधयेत्। एतस्मिन् आयोजने अमृतकाले सन्ततीनां योगदानप्रदर्शकः शक्तीकरणप्रदर्शकश्च अमृतकाले एनसीसी विषयकः सांस्कृतिककार्यक्रमः अपि भवेत्। वसुधैव कुटुम्बकम् इत्यनुसारं वास्तविकभारतीयभावनायाः अनुरूपं 22 शताधिकाः एनसीसी कैडेट्स इत्येते अथ 24 देशेभ्यः युवसदस्याः एतस्मिन् वर्षे पथसञ्चलने सम्मिलिताः स्युः। कार्यक्रमे प्रधानमन्त्री श्रेष्ठसदस्यान् पुरस्कारान् अपि प्रदास्यति। विशिष्टातिथिरूपेण वाइब्रेंट विलेज इति ग्रामेभ्यः 400 सरपञ्चपदभाजाः देशस्य च विभिन्नभागेभ्यः स्वयं सहायता समूहसम्बद्धाः शताधिकाः महिलाः सम्मिलिताः भवेयुः इति। ऐषमः पद्मपुरस्काराः फ्रांस भारतदेशयोः सम्बद्धेभ्यः अतिविशिष्टाः सन्ति। विशेषरूपेण तादृशे समये यदा फ्रांसदेशीयः राष्ट्रपतिः इमैनुएल मैक्रोन् इत्येषः गणतन्त्रदिवससमारोहे अत्र मुख्यातिथित्वम् अभजत। अवधानयोग्यं यत् फ्रांसदेशीयेभ्यः 4 नागरिकेभ्योऽपि पद्मपुरस्कारघोषणा सञ्जाता अस्ति। एषस्तावत् प्रथमः अवसरः अस्ति यदा भारतं 4 फ्रांस नागरिकेभ्यः विभिन्नक्षेत्रेषु तेषां विशेषयोगदानाय पद्मपुरस्कारेण सम्मानितं करिष्यति। पद्मपुरस्कारभाक्षु फ्रांसदेशीयः 100-वर्षीयः योगगुरुः शार्लोट शॉपिन् इत्येषः योगविशेषज्ञश्च आयुर्वेदचिकित्सकश्च किरणव्यासः संस्कृत आचार्यः विद्वान् च पियेर सिल्वेन् फिलियोज़ॉइट् अथ प्राच्यविद्याविद् फ्रेड नेग्रिड इत्यसौ च सम्मिलितः अस्ति। 75तमे गणतन्त्रदिवसावसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः राष्ट्रपतिभवने 8 होम रिसेप्शन इति विशिष्टभोजनस्य आयोजनम् अकरोत्। आयोजने उपराष्ट्रपतिं जगदीपधनकड़वर्यं प्रधानमन्त्रिणं नरेन्द्रमोदिनं फ्रांसदेशस्य च राष्ट्रपति इमैनुएल मैक्रोन् इत्येतं समेत्य अनेके गणमान्याः तत्र समुपस्थिताः आसन्। फ्रांस देशस्य राष्ट्रपतिपदासीनस्य इमैनुएल मैक्रोन् इत्येतस्य भारतयात्रा विषये विदेशसचिवः विनय क्वात्रा उक्तवान् यत् फ्रांस देशस्य राष्ट्रपतिः भारतस्य राजकीययात्रायाम् अस्ति। सः उक्तवान् यत् जयपुरे प्रधानमन्त्री नरेन्द्रमोदिनः
राष्ट्रपति मैक्रोन् इत्येतस्य च मध्ये रात्रिभोजनचर्चायाम् उभयोः देशयोः द्विपक्षीयसन्ध्ययोः प्राथमिकता लक्षितक्षेत्रीयवैश्विकस्तराणां च हितमहत्वयोः प्रकरणानि सम्मिलितानि आसन्। Two countries have agreed to adopt a defense production roadmap. Now, the name itself is very clear that the focus and the priority of defense cooperation through this roadmap is to actually identify opportunities for partnership in the defense industrial sector that prioritize co-designing, co-development, co-production, with the whole, and also building the defense supply chains between the two countries, so that they can not only fulfill the defense needs of India and France, but also can be a useful contributor to the security partnership with other countries who might be in use of similar products. विदेश सचिवः विनय क्वात्रा कथितवान् यत् फ्रांस देशस्य दक्षिणवर्ती नगरे मार्शेले इत्येतस्मिन् भारतीय वाणिज्य दूतावासे हैदराबाद स्थिते च फ्रांसीसी ब्यूरो इत्येतस्मिन् अयं च अधुना परिचालनाय पूर्णतः सन्नद्धतां गतौ। The Indian consulate in southern city of France in Marseille and the French bureau in Hyderabad are now fully ready to be operational. Announcement also by both the countries to set up a solar academy in Senegal under the Star C program of the International Solar Alliance, which, as you know, India and France had launched in 2015. And another announcement with regard to French support, which has always been very strong and forthcoming for India's candidacy to the Indian International Energy Agency, as also as India's support to the third UN Ocean Conference to be co-hosted by France and Costa Rica in Nice in 2025. अथ खेलवार्तासु भारत इंग्लैंड दलयोर्मध्ये मिथः पंचश स्पर्धात्मिकायाः निकषस्पर्धायाः प्रथमा स्पर्धा हैदराबाद इत्यत्र प्रवर्तमाना अस्ति। अद्य क्रीडायाः तृतीयः दिवसः दृढस्थितौ विद्यमानं भारतीयं दलम् अधिकाधिकान् धावनाङ्कान् समर्जयितुं प्रयतेत इति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।